नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वच्छायाणं नमो लोये सव्वसाहुणं एषु पञ्चणमुक्कारो सव्वपावपणासनो मङ्गलानं च सव्वेसिं पढमं हवै मङ्गलम्। उद्योतकं दलितपापतमोहितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालुम्बनं भवजले पततां जनानां वालुम्बनं भवजले पततां जनानां संस्तुतः सकलवाङ्मय तत्त्वबोधाद् उद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारैः स्तोष्यैकिलाहमपि तं प्रथमं जिनेन्द्रम् स्तोष्यैकिलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्बम् अन्यः क इच्छति जनः सहसा ग्रहीतुम् अन्यः क इच्छति जनः सहसा ग्रहीतुम्। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमं मुनिधिं भुजाभ्याम् को वा तरीतुमलमं मुनिधिं भुजाभ्याम्।
सौष्ठवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रम् नाभ्येति किं निजशिशुः परिपालनार्थम् नाभ्येति किं निजशिशुः परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मा यत्कोकिलः किल मधो मधुरं विरोति तच्चारुच्युतकलिका निकरैकहेतुः तच्चारुच्युतकलिका निकरैकहेतुः तत्संस्तवेन भवसन्तति सन्निबद्धम् पापं क्षणात् क्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशु भिन्नमिव शार्वरमन्धकारम् सूर्यांशु भिन्नमिव शार्वरमन्धकारम् मत्वेति नाथ तव संस्तवनं मयेदम् आरभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ताफलद्युतिमुपैति ननूदबिन्दुः मुक्ताफलद्युतिमुपैति ननूदबिन्दुः आस्तां तवस्तवनमस्तसमस्तदोषम् तत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी पद्माकरेषु जलजानि विकासभाञ्जी नात्यद्भुतं भुवनभूषण भूतनाथ भूतैर्गुणैर्भुवि भवन्तमभिष्टुवन्तः
ग्रसितुं कैच्छेत्। शान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितश्रीभुवनैकललामभूत। तावन्त एव खलु ते प्रणवः पृथिव्यां, यत्ते समानमपरं न हि रूपमस्ति। यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्वते सुरनरोरगनेत्रहारी, निःशेषनिर्जितजगत्त्रितयोपमानं। बिम्बं कलङ्कमलिनं त्वनिशाकरस्य, यद्वासरे भवति पाण्डुपलाशकल्पम्। यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डल शशाङ्ककलाकलाप, शुभ्रा गुणास्त्रिभुवनं कवलङ्घयन्ति। ये संश्रितास्त्रिजगदीश्वरनाथमेकं, कस्तान्निवारयति सञ्चरतो यथेष्टम्। कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम्। कल्पान्तकालमरुताचलिताचलेन, किं मन्दराद्रिशिखरं चलितं कदाचित्। किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरः, कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातुमर्तां चलिताचलाना, दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्यः, स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्भोदरोदरनिरुद्धमहाप्रभावः, सूर्यातिशायि महिमासि मुनीन्द्रलोके।
मुनीन्द्रलोके सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बम् विद्योतयज्जगदपूर्वशशाङ्कबिम्बम् किं शर्वरीषु शशिनान्वि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रैः कार्यं कियज्जलधरैर्जलभारनम्रैः ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि नैवं तु काचशकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमिति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनो हरति नाथ भवान्तरेऽपि कश्चिन्मनो हरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं त्वदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदंशुजालम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् मां मनन्ति मुनयः परमं पुमांसम् आदित्यवर्णममलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं
शिवस्य मुनीन्द्रपन्थाः नान्यः शिव शिवपदस्य मुनीन्द्रपन्थाः त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विबुधार्चित बुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् दातासि धीर शिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि त्रिभुवनार्चि अरायनाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय तुभ्यं नमो जिनभवोदधिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश दोषैरुपात्तविविधाश्रयजातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपेक्षितोऽसि स्वप्नान्तरेऽपि न कदाचिदपेक्षितोऽसि उच्चैरशोकतरुसंश्रितमुन्मयूखम् आभाति रूपममलं भवतो नितान्तम् स्पष्टोल्लसत् किरणमस्ततमोवितानम् बिम्बं रवेरिव पयोधर पार्श्ववर्ती बिम्बं रवेरिव पयोधर पार्श्ववर्ती सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातम् बिम्बं वियद् विलसदंशुलता
शिरसीव सहस्ररश्मेः तुङ्गोदयाद्रिशिरसीव सहस्ररश्मेः चलचामरचारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम् उच्चशशाङ्कशुचिनिर्झरवारिधारम् उच्चैस्तटं सुरगिरेरिव शातकम्भम् उच्चैस्तटं सुरगिरेरिव शातकम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्तम् उच्चैस्थितं सगितभानुकर प्रतापम् मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापयत् त्रिजगतः परमेश्वरत्वम् प्रख्यापयत् त्रिजगतः परमेश्वरत्वम् निद्रहे मनव पङ्कजपुञ्जकान्ति पर्युल्लसन्नकमयूखशिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रदत्तः पद्मानि तत्र विबुधः परिकल्पयन्ति पद्मानि तत्र विबुधः परिकल्पयन्ति इत्थं यथा तव विभूतिरभुजिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभा दिनकृतः प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि तादृक्कुतो ग्रहगणस्य विकासिनोऽपि तन्मदामिलविलोलकपोलमूल मत्तभ्रमत् भ्रमरनादविवृद्धकोपम् ऐरावताभविभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानां दृष्ट्वा भयं भवति नो भवदाश्रितानाम् भिन्नेभकुम्भगलदुज्ज्वलशोणिताक्त मुक्ताफल प्रकरभूषितभूमिभागः बद्धक्रमः क्रमगतं हरिणा
जलसंश्रितं ते नाक्रामति क्रमयुगाचलसंश्रितं ते कल्पान्तकालपवनोद्धतवह्निकल्पम् दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गम् विश्वं जिगत्सुमिव सम्मुखमापतन्तम् त्वन्नामकीर्तनजलं शमयत्यशेषम् त्वन्नामकीर्तनजलं शमयत्यशेषम् रक्ते क्षणं समदकोकिलकण्ठनीलम् क्रोधोद्धतं फणिनमुत्कलमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्कः तन्नामनागदमनि हृदयस्य पुंसः त्वन्नामनागदमनि हृदयस्य पुंसः वल्गतुरङ्गगजगर्जितभीमनादम् आजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धम् तत्कीर्तनात्तमयिवाशुभिदामुपैति तत्कीर्तनात्तमयिवाशुभिदामुपैति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोधभीमे युद्धे जयं विजितदुर्जय जेयपक्षाः त्वत्पादपङ्कजवनाश्रयिणो लभन्ते त्वत्पादपङ्कजवनाश्रयिणो लभन्ते अम्भोनिधौ क्षुभितभीषणनक्रचक्र पाठीनपीठभयदोल्बणबाणवाग्नम् रङ्गतरङ्गशिखरस्थितयानपात्राः त्रासं विहाय भवतः स्मरणात् व्रजन्ति त्रासं विहाय भवतः स्मरणात् व्रजन्ति उद्भूतभीषणजलोधरभारभुग्नाः शोचां दशामुपगताश्रुतजीविताशाः
भवन्ति मकरध्वजतुल्यरूपाः मर्त्या भवन्ति मकरध्वजतुल्यरूपाः आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिघृष्टजङ्घाः त्वन्नाममन्त्रमनिशं मनुजा स्मरन्तः सत्यस्वयं विगतबन्धभया भवन्ति सत्यस्वयं विगतबन्धभया भवन्ति मत्तद्विपेन्द्रमृगराजदवानलाहि संग्रामवारिधि महोदरबन्धनोत्थम् तस्याशुनाशमुपयाति भयं ह्येव यस्तावकं स्तवमिमं मतिमानधीते यस्तावकं स्तवमिमं मतिमानधीते स्तोत्रस्रजं तव जिनेन्द्रगुणैर्निबद्धां भक्त्या मया रुचिरवर्णविचित्रपुष्पां धत्ते जनो यैह कण्ठगतामजस्रं तं मानतुङ्गमवशा समुपैति लक्ष्मीः तं मानतुङ्गमवशा समुपैति लक्ष्मीः गम्भीरताररवपूरितदिग्विभागः त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराज जय घोषणघोषकः सन् हे दुन्दुभिर्ध्वनति ते यशसः प्रवादी हे दुन्दुभिर्ध्वनति ते यशसः प्रवादी मन्दारसुन्दरनमेरुसुपारिजात सन्तानकादिकुसुमोत्करवृष्टिरुद्धा गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्यादिवः पतति ते वचसां ततिर्वा दिव्यादिवः पतति ते वचसां ततिर्वा शुम्भत्प्रभावलय भूरि विभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकरनिरन्तरं
नित्यपि निशामपि सोमसौम्याम् स्वर्गापवर्गगममार्गविमार्गणेष्टः सद्धर्मतत्त्वकथनैकपटो स्त्रीलोक्याः दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणामगुणै प्रयुज्यः भाषा स्वभाव परिणामगुणैर्प्रयुज्यः